वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्त्यसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये विराजति वाक्पतङ्गा शिश्रिये प्रत्यस्य वहद्युभिः प्राणादपानत्यन्तश्चरति रोचनाय व्याख्यान्महिषास्तु वः क्रुद्धः परोपमन्युन् यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि मन्युपराप्तश्च पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रचोदरी सदने सत्यायने सीदा समुद्रपति सावित्री हनो देवी मह्यगी महोधरणी महोव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिहा वायुमती जलशयनी श्रियं धाराया सत्यन्धोपरि मेदिनी परिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियाम् लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि धराय प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपाम् यामस्यावुपसृणामि वाचम् महीं देवीं विष्णुपत्नीमजोर्याम् मेनागो हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महेन्द्रिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रवयिच्छमाना पुण्यग्रस्वाकं यजमानाय गृह्णति गृणाहि श्रुतवति सविधराधिपत्यै पयस्वधीरन्तिराशानोऽस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषा नासहसो या मनोता बृहस्पतिर्मातरिस्वोतवायुः सन्धुवानावाता अभिनो गृह्णन्तु विष्टम्भो दिवो धरुणः पृथिव्याम् अस्येषा नाजगतो विष्णुपत्नी मातरिस्वासन्नस्तपतु सूर्यः अहानिशम्भवन्तु नः सकं रात्रिः प्रतिधीयताम् संषाणो व्यच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुमृटीका सरस्वती व्योमसन्दृशी जैवास्त्वशिवास्तु मद्वा
स्वमन्तो भूयास्ममावास्त्वश्चित्स्मक्यवास्तस्य भूया योऽस्मान्वेष्टियं च वयं विष्मः प्रतिष्ठावन्तो भूया स्वमय प्रतिष्ठाया चेत्वाह्य प्रतिष्ठस्य भूया योऽस्मान् द्वेष्टियं च वयं विष्मः आवातवाहि भेषजम् विवातवाहि यत्रपः हि विश्वभेषजो देवा मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयेन्द्र इन्द्रियं दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो दधातु परिपादमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथिवी उदद्यौः कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचेष्टया वृता कस्वा सत्यो मदानाम् मगुंहिष्ठो मत्सदन्धसा दृढाचिदारुजे वसो अभिजुनः सखीनाममिता चरितॄणाम् शतं भवास्योतिभिः सुपर्णा उपसेदुरिन्द्रम् प्रियमेधारुषयो नाधमानाः अपध्वान्तमोर्नुहि पूर्धिचक्षर्ममुग्ध्यस्मान् निधजेव बद्धानि नो देवीरविष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्ते चर्जनीनाम् अपोयाचामि भेषज मित्रान आपवोषधयः सन्तु दुर्मित्रा तस्मै भूयासुर्योऽस्मान्वेष्टियं च वयं विस्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उदतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजगं समयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजगं समयतु यो शान्तादादित्येन शान्ता सा मे शान्ता सुजगं समयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिर्दिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रेश्चक्रे सदृजश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चेतानि मोत्तिष्ठन्तु मनोत्तिष्ठन्तु क्रेश्चदपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चेतानि मामाहादिषु
उदायुषा स्वायुषा दोषधीनागं रसेनोत्पर्जन्यस्य सुष्मेणोदस्साममृतागम् अनो चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजेदा श्याम शरदः शतं चक्षुसूर्यं दृशे उदगान्महतोन्नवा विभ्राजमानः शरीरस्य मध्यां समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु अमायुरयानि सर्वमायुरयानि आभिर्गीर्भिर्यदतो नमो नमः प्यायय हरिवो वर्धमानः यदा स्तोत्रेभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधरे स्यामा ब्रह्म प्रावादिष्मतन्नो आहासीत् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याह्यास्यामः वर्णस्वरः मात्राफलं सामसन्तानः यद्यदशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथा तस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिवेद्यमधिप्रजमध्यात्मा तामहासंहितायत्याचक्षते अथाधिलोक पृथिवीपूर्वरूपम् द्यौरुत्तररूप आकाशसन्धिः वायुस्सन्धान इत्यधिलोकम् अथाधिज्योतिष अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतस्सन्धानम् इत्यधिज्योतिषम् अथाधिविद्या आचार्यपूर्वरूपम् अन्तेवास्योत्तररूपम् विद्यासन्धिः प्रवचनकं सन्धानम् इत्यधिविद्यम् अथाधिप्रजा मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकं सन्धानम् इत्यधिप्रजम् अथाध्यात्मा अधरानुपूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मा इति महासंहिताः एवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नार्केण सुवर्गेण लोकेन छन्दसा मृषभो विश्वरूपः छन्दोऽव्योऽध्यमृता सम्बभूव त्वमेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूय
भूयासम् शरीरं मे विचर्षण जुक्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुव ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय आवहन्ति विदन्वाना पर्वाणा चिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह सोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा यान्वस्य सोमानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे गाहन्वयमृगे स्वाहा यथा प्रवतायन्ति यथामासार्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वधः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवस्व भरिति वा एतास्तिस्रो व्याहृदयः तासामुहस्मै तान् चतुर्थी महाजमस्य प्रवेदयत् मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवता भूरिति वा अयं लोकः भुव इत्यन्तरिक्ष सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वै अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्गंसि महीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजोगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्येन वाव सर्वे प्राणामहीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृदयः आयो वेदा सवेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति तय एषोऽन्त्रहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एतस्तन इवाबलं पते सेन्द्रयोनिः यत्रासोके शान्तो विवर्तते शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम्
आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्म प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वके कर्ममागं सज्ञस्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचते पान्तं वा इदगं सर्वम् पाङ्क्ते नैव पाङ्क्तज्ञस्पृणोतीति ओमिति ब्रह्म ओमितीदगं सर्वम् ओमित्येतदनहृदयः स्मवाप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगं सोमिति सहस्राणि सगं सन्ति ओमित्यध्वर्यो प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नः ब्रह्मोपाप्नवानिति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मनुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवताराधीतरः तप इति तपो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने एवेति नाकमोद्गल्यः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगं सवर्चस सुमेधा अमृतोक्षितः इति त्रिसङ्गोर्वेदानुवचने वेदमनोत्याचार्योऽन्ते वासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमादः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्रं मा व्यवसेत्सीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय
प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि के चास्मच्छ्रेयागंसो ब्राह्मणाः तेषान्वयासनेन प्रश्वसितव्यम् श्रद्धया देय अश्रद्धया देयम् श्रिया देय धिया देयम् भिया देय संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः लोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तत्र वर्तेथाः अथाभ्याख्यातेषु एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एषदनुशासनम् एवमुपासितव्या एवमुचैतदुपास्य सन्नो मित्रः संवरुणः न भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीत् वक्तारम् ॐ शान्तिः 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 ब्रह्मविदाय प्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अभ्यपृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते राष्ट्राश्च पृथिवेगश्रिताः अथो अन्नेनैव जीवन्ति अदेन तपीयन्तं ततः अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानां
ज्येष्ठम् तस्मात् सर्वौषधमुच्यते भूतानि जायन्ते जातान्यन्येन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नन्तरिच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्योऽन्तर आत्मा प्राणमयः तेनैष पूर्णः समायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य प्राण एव शिरः ज्ञानो दक्षिणपक्षः अपानवुत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुधमुच्यत इति तस्यैष एव शारीर आत्मा यत्पूर्वस्य तस्माद्वाये तस्मात् प्राणमयात् अन्येन्दर आत्मा मनोमयः तेनैष पूर्णः समायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य यजुरेव शिरः दक्षिणपक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शरीर आत्मा पूर्वस्यास्माद्वाये तस्मान्मनोमयात् अन्योऽन्तर आत्मा विज्ञानमयः तेनैष पूर्णः एष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः दक्षिणपक्षः सत्यमुत्तरः पक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ज्ञानं यज्ञन्तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष स एव शारीर आत्मा पूर्वस्य तस्माद्वाये तस्माद् विज्ञानमयात् अन्योऽन्तर आत्मानन्दमयः तेनैष पूर्णः सवायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव एव
स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्या अथातो प्रश्नाः उत विद्वानमुन् लोकं प्रेत्या कश्चन गच्छति आहो विद्वानमुन् लोकं प्रेत्या कश्चित् समेस्नुता शोकामयता बहुस्यां प्रजायेति सतपोतप्यता सदपस्तत्त्वा जगं सर्वमसृजता यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य तद्गच्छत्यभवत् निरुक्तं च निरुक्तम् अधीः भगवो ब्रह्मेति तस्मात् ज्ञातस्व तपो ब्रह्मेति सदपोदप्यता सदपस्तत्त्वा मनो ब्रह्मेति दिव्यजानात् मनसोऽत्येव कल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनःप्रयञ्चभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सदपोदप्यता सदपस्तत्त्वा గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేళ కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు వెట్టే వేళ పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు వెట్టే వేళ పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేళ కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా
సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన ఇవల జవులు నీకు నేలే వెంకటపతి సవరణికెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సవరణికెమ్మోవి సవి కంటేనా గంధము పూసే వేలే కమ్మని మీనా ఈ గంధము నీ మేరి తావి కంటే నెక్కుడా గంధము పూసే వేలే కమ్మని మే